परन्तु अस्मिन् सत्रे कथं सः ताडयति, सः एकः, सः अपि सम्यक् ताडयति कन्दुकम्। इदानीं कन्दुक प्रक्षेपकः तत् प्रक्षेपणं करिष्यति, सः तु मन्दं मन्दं गत्वा सः गच्छति, परन्तु सः तीव्रेण तत्र कन्दुकस्य प्रक्षेपणं करुणादस्थलः दलस्य दलनायकः अभिषेक दुबे महोदयः, सः तु सम्यक्तया ताडनं करोति। एतस्मात् पूर्वं सः अपि दीपकः तु तीव्रगत्या एव कन्दुकस्य प्रक्षेपणं करोति। तस्य पादः वेगेन तत्र कथं सः कन्दुकस्य ग्रहणं करिष्यति, अयं प्रक्षेपणं करोति, तस्य यः भावना तत्र सम्यक्तया अनेन ताडितं कन्दुकं, परन्तु एकः एव अङ्कः लब्धः। इदानीं पर्यन्तम् इदं तृतीयं सत्रम् अभिषेक दुबे महोदय